ॐ अरुणाय नमः। ॐ शरण्याय नमः। ॐ करुणारससिन्धवे नमः। ॐ असमानबलाय नमः। ॐ आर्तरक्षकाय नमः। ॐ आदित्याय नमः। ॐ आधिभूताय नमः। ॐ अखिलागमवेधिने नमः। ॐ अच्युताय नमः। ॐ अखिलज्ञाय नमः। ॐ अनन्ताय नमः। ॐ इनाय नमः। ॐ विश्वरूपाय नमः। ॐ इज्याय नमः। ॐ इन्द्राय नमः। ॐ भानवे नमः। ॐ इन्दिरामन्दिराप्ताय नमः। ॐ वन्दनीयाय नमः। ॐ ईशाय नमः। ॐ सुप्रसन्नाय नमः। ॐ सुशीलाय नमः। ॐ सुवर्चसे नमः। ॐ वसुप्रधाय नमः। ॐ वसवे नमः। ॐ वासुदेवाय नमः। ॐ उज्ज्वलाय नमः। ॐ उग्ररूपाय नमः। ॐ ऊर्ध्वकाय नमः। ॐ विवस्वते नमः। ॐ उद्यत्किरणजालाय नमः। ॐ हृषीकेशाय नमः। ॐ ऊर्जस्वलाय नमः। ॐ वीराय नमः। ॐ निर्जराय नमः। ॐ जयाय नमः। ॐ ऊर्ध्वयभावरूपयुक्तसारथये नमः। ॐ ऋषिवन्ध्याय नमः। ॐ ऋग्रन्त्रे नमः। ॐ वृक्षचक्रचराय नमः। ॐ ऋजुस्वभावचित्ताय नमः। ॐ नित्यस्तुत्याय नमः। ॐ ऋकारमातृकावर्णरूपाय नमः। ॐ उज्ज्वलतेजसे नमः। ॐ वृक्षाधिनाथमित्राय नमः। ॐ पुष्कराक्षाय नमः। ॐ लुप्तदन्ताय नमः। ॐ शान्ताय नमः। ॐ कान्तिदाय नमः। ॐ घनाय नमः। ॐ कनत्कनकभूषाय नमः। ॐ खद्योताय नमः। ॐ लूणिताखिलदैत्याय नमः। ॐ सत्यानन्दस्वरूपिणे नमः। ॐ अपवर्गप्रदाय नमः। ॐ आर्तशरण्याय नमः। ॐ एकाकिने नमः। ॐ भगवते नमः। ॐ सृष्टिस्थित्यन्तकारिणे नमः। ॐ गुणात्मने नमः। ॐ गृणिभृते नमः। ॐ बृहते नमः। ॐ ब्रह्मणे नमः। ॐ ऐश्वर्यदाय नमः। ॐ शर्वाय नमः। ॐ हरिदस्वाय नमः। ॐ सौरये नमः। ॐ दशदिक्सम्प्रकाशाय नमः। ॐ भक्तवश्याय नमः। ॐ ओजस्कराय नमः। ॐ जैने नमः। ॐ जगदानन्दहेतवे नमः। ॐ जन्ममृत्युजराव्याधिवर्जिताय नमः। ॐ औच्चस्थानसमारूढरथस्थाय नमः। ॐ असुरारये नमः। ॐ कमनीयकराय नमः। ॐ अब्जवल्लभाय नमः। ॐ अन्तर्बहिःप्रकाशाय नमः। ॐ अचिन्त्याय नमः। ॐ आत्मरूपिणे नमः। ॐ अच्युताय नमः। ॐ अमरेशाय नमः। ॐ परस्मै ज्योतिषे नमः। ॐ अहस्कराय नमः। ॐ रवये नमः। ॐ हरये नमः। ॐ परमात्मने नमः। ॐ तरुणाय नमः। ॐ वरेण्याय नमः। ॐ ग्रहाणां पतये नमः। ॐ भास्कराय नमः। ॐ आदिमध्यान्तरहिताय नमः। ॐ सौख्यप्रदाय नमः। ॐ सकलजगतां पतये नमः। ॐ सूर्याय नमः। ॐ कवये नमः। ॐ नारायणाय नमः। ॐ परेशाय नमः। ॐ तेजोरूपाय नमः। ॐ श्रीं हिरण्यगर्भाय नमः। ॐ ह्रीं सम्पत्कराय नमः। ॐ ऐं इष्टार्थदाय नमः। ॐ अनुप्रसन्नाय नमः। ॐ श्रीमते नमः। ॐ श्रेयसे नमः। ॐ भक्तकोटिसौख्यप्रदायिने नमः। ॐ निखिलागमवेद्याय नमः। ॐ नित्यानन्दाय नमः। ॐ श्रीसूर्यनारायणाय नमः।